एषः वृत्तिहीनः मानवः सर्वत्र एतस्य तिरस्कारः एव भवति। अरे यशोधना, तव आयुः वर्धते, पत्नी अस्ति, पुत्रः अपि अस्ति, किं त्वं गृहजनानां विषये न चिन्तयसि? धनार्जनं कदा करिष्यसि पुत्र? त्वं तु पृथिव्याः भारः असि, आदिनं मित्रैः सह क्रीडनं भ्रमणं केवलं, भोजनं निःशुल्कं न आयाति, न लज्जसे। पुत्र सजल, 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 अत्र आगच्छ, सजल। मया सह कोऽपि सम्यक्तया वार्तामपि न करोति। अस्तु, भ्रातुः समीपे गच्छामि। प्रातः किं मम नेत्रयोः स्नेहः न दृश्यते? कदाचित् मां प्रेम्णा पश्यतु। मनोरमे, महोदय, भवान् अस्मिन् मासेऽपि वेतनं न दत्तवान्। भवतः पिता वदति यत् मम वेतनं भवान् एव दास्यति। कदा दास्यति? त्रयः मासाः व्यतीताः, भवतः पितुः समीपे धनं नास्ति, भवतः माता भवतः सर्वदा निन्दति, एवं न चलिष्यति महोदय। दास्यामि, दास्यामि। अरे, यशोधना आगच्छति, कदाचित् धनयाचनं करिष्यति। अस्तु, एतेन सह वार्तामेव न करिष्यामि। हे बुद्धिमन्, धनम् उपार्जयस्व, धनेन सर्वे वशीभूताः भवन्ति। एषः मम पुत्रः वृत्तिं प्राप्तुं प्रयासं करोति, परन्तु सफलः न भवति। सत्यम्, इदानीं तु वृत्तिहीनता काचित् महती समस्या अस्ति। अद्य बहवः शिक्षिताः युवकाः वृत्तिहीनतायाः कारणेन दुःखसागरे निमग्नाः सन्ति। मित्र, ते एव शिक्षिताः युवकाः वृत्तिविहीनाः सन्ति, ये वृत्तेः प्राप्तौ प्रमादं कुर्वन्ति। ते शिक्षिताः तु सन्ति, परन्तु परिश्रमशीलाः न सन्ति। परिश्रमेण सामर्थ्यम् आगच्छति, सामर्थ्येन वृत्तिः प्राप्यते एव। आम्, सामर्थ्यवान् क्रियावान् च वृत्तिं प्राप्नोति एव। अत एव एतं वदामि, पुत्र, योगं पठ, आयुर्वेदं पठ, वैदिकगणितं पठ, तत्र वृत्तेः महान् अवसरः अस्ति। आम्, सत्यम्। प्राणं देवा अनुप्राणन्ति, मनुष्याः पशवश्च ये, प्राणो हि भूतानामायुः, तस्मात् सर्वायुषमुच्यते। तात, अहं भारतीय विद्यानां अध्ययनं कर्तुं गुरुकुलं गच्छामि। तत्र आयुर्वेदशास्त्रे, योगशास्त्रे च अनुसंधानं कृत्वा भारतीय चिकित्साविज्ञानस्य रहस्योद्घाटनं करिष्यामि। साधु पुत्र, साधु। गच्छ, यशस्वी भव।